क्रियते तत्र नवस्तोमाः प्रधानाः भवन्ति तत्र षट् विषमाः त्रयः स्तोमाः समाप्ति तत्र विषमास्तोमास्तावर एवं वर्तन्ते द्रुवस्तोमो नाम नवत्वसंख्या द्रुवदिति तत्र एकावलीतं द्रुवद् भवति तत्र एकैकस्मिन्नपि तन्तौ पुनः त्रयः अंशवः भवन्ति इति कृत्वा तत्र द्रुवत्वं तासां द्रुवतं द्रुवतम् एकैकामपि वेदान्ते वर्तते सः तद्वत् अत्र परन्तु द्रुवदिति शब्दः यथा षण्णवति वारं तस्य तन्तो एवं कृत्वा शरीरम् उत्पन्नं भवति परन्तु सर्वम् इदानीं भवद्भिः किमुक्तम् इत्युक्तौ सर्वम् अत्र प्रकृत्यादिभिः आत्मानं सह विविधतया न जानन्ति तथापि तस्य बाह्यविषयेषु वैराग्यं जायते तादृश वैराग्येन जायमानदुष्टय नाम पञ्च विषयाः ये वर्तन्ते तेषु विषयेषु तस्य वैराग्यं यद्यपि सः तदेव आत्मत्वेन मन्ते तथापि तस्य वैराग्यं तद्विषये तेन जायमानदृष्टिः जनादिदानेन आराधनं